हरि ओम सहस्रते रेखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः स्मृत्वा त्यतिष्ठदशाङ्गुलं पुरुष एव दग्ं सर्वं यद्भूतं यच्च भाव्यं वा भूतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमातो यायांश पुरुषः पादोश्च विश्वा भूतानि त्रिपादस्यामृतं दिवा मृतं दिवि त्रिपादोर्ध्व उदयपुरुषः पादोष्येह भवत्मुनः ततो विक्वं व्यक्रामत्सासनानसने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञाः सर्वभूतः संभृतं प्रेखदाज्यं वा पशुंसांश्चक्रे वायव्यानारण्य ग्राम्याश्चये तस्माद्यज्ञाः सर्वभूतरिचः सामानि यज्ञिरे छन्दांसि यज्ञिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जे केचोभयादतः गावो हजगिरे तस्माज्जाता अजावयः तां यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्याधिकयश्च ये यत्पुरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य दिव्यैषः पद्भ्यां शूद्रो अजायत चंद्रमा मनसो जात चक्षोः सूर्यो अजायत श्रोत्राद्वायुष्य प्राणश्च मुखाद्यग्निरजायत नाभ्या आसीदन्तरिक्षकुं श्रेष्णोर्द्योः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोश्चासीदाज्यं रेक्मैद्मः सरद्धभिः सप्तास्य सन्परिधयश्रीः सप्तसमिधः कृताः देवा यज्ञं तन्वाना अपत्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्य सन्न तेहनाकं महिमानः सचन्त्र यत्र पूर्वे साध्याः सन्ति देवाः। ओम अथ श्री सुक्तम ओम ह्रीं हिरण्यवर्णां हरिणीं सुवर्णतस्जां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् आश्वपूर्वां रथमद्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपवये श्रीमादेवी जुष्टां कांसोस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनेमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेण सतां तां वृणोमि आदित्यवर्णे तपसो जातो वनस्पतेस्तवृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्यामणिना सह प्रादुर्भूतोऽसुराष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे श्रुत्पिपासां लाञ्ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असवृद्धिं च सर्वां निर्णय मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करिष्यिणीं ईश्वरीं सर्वभूतानां तां होपवये श्रियम्
मनसा कामाकुतिं वाचा सत्यमसिमहि पशूनां रूपमन्नस्य मयि श्रीः श्रेतां सह कर्दमेन प्रजाभूता मयि संभव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीं आपस्सृजन्तु स्निग्धानि चिक्लीता वस मे ग्रहे निज देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां नीलमयीं लक्ष्मीं जातवेदो महाबः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महाबः ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतिं गावो दास्यो स्वान्विन्देयं पुरुषाणाम् यः शुचि प्रयतो भूत्वा जुहुयादाचिमन्वहां सुसूक्तं पञ्चदशर्चाञ्चा श्रीकामः सततं जपेत् शीर्ष्यते लक्ष्मीश्च पत्न्या वहोरात्रे पारसवे नक्षत्राणि रूपमस्मिनोऽभ्यात्तं वा कृष्णन्निखाणा मुम्मयिखाणा सर्वलोकं मयिखाणा जगदम्बार्पणमस्तु। स्वस्ति वाचनं मा हरिः ॐ मा आनो भद्राः क्रतवो जन्तु विश्वतो दब्दासो अपरीतास उद्भिदः देवानो जथा सदमृद्धे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासु मतिर्जूयतां देवानां रातिरभिनो निवर्ततां मा देवानां सख्यं पसेति मा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रिदम् अर्जमणं वरुणगुं सोममस्मिना सरस्वती नः सुभगमयस्करत तन्नो वातो मयो भुवातु भेकजन्तन्माता पृथिवी तत्पिता द्यौः तद्गावानः सोमसुतो मयो भुवस्तदस्विना ऋणुता दिष्ण्या जुवम् तं सानं जगतस्तसुखत्पतिं धियं जिन्वमवसेहुमहे वयम् ऊखानो जथा वेदसामसमृद्धे रक्षिता वायुरदब्धः स्वस्ति स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु श्रीघदस्वामरुतः प्रश्निमातरः सुभञ्जावानो विदथे कुजग्मयः अग्निजिह्वा मनवः सूरचक्षसो विश्वेनो देवा अवसाकमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जयत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्वसे महि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवायत्रान्न शिखला जरसन्तनूनां पुत्रासो पितरो भवन्ति मानो मध्यारीरिखतायुर्गन्तोः आदित्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः स्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जन्तुवम् द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो जतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः शान्तिः शान्तिः शान्तिर्भवतु सर्वारिष्टसकलोपद्रव शान्तिरस्तु।